गन्धाक्षतपुष्पाणि गृहीत्वा पूजा प्रतिज्ञा संकल्पहं विष्णुर्विष्णु विष्णु विष्णुः अद्य हि ब्राह्मणो नैऋत्य प्रार्थये श्रीस्वीद्वारः कल्पे भयवसमनमन्त्रेष्टाविंस्तमे कलियुगे कलिप्रथम तृणे जम्बूर्द्वीपे भूर्लोके भरतखण्डे भारतवर्षे आर्यवर्ते गतिसान्द्रते पुण्यप्रदेशे बद्रीकारण्ये मध्ये केदारखण्डान्तर्गते दक्षप्रक्षेत्रे हरिद्वारक्षेत्रे हरिद्वारक्षेत्रान्तर्गते अद्य दिवसे अत्र स्थाने विशेषतरः मम यजमानस्य दीपधाम द्वारा समस्त यजमाने सकलकामना सिद्ध्यर्थे विशेषतराद्य दिवसे अद्य दिवसे श्रावणमासे शुभे कृष्णपक्षे सुपुण्यनाम्नो ततो अमावस्या नाम्नो ततो मघानाम्ने नक्षत्रान्तरे शिवयोगान्तरे चतुष्पति योगान्तरे चन्द्रवासरं श्रुति स्मृतिफलप्राप्त्यर्थे विशेषतरं मम यजमानस्य देवधाम द्वारा समस्त यजमान सकल कामना सिद्ध्यर्थे दिवसे मम यजमानस्य देवधाम द्वारा समस्त यजमानस्य सकल कामना सिद्ध्यर्थे समस्त यजमानस्य प्रवारसहितस्य अखिलकुटुम्बस्य दीर्घधन्धन ऐश्वर्यभिवृद्धिर्थे श्रुति सिंह प्राणफल प्राप्त्यर्थे अप्राप्त सिंह प्राप्त्यर्थे प्राप्त लक्ष्मी चिरकाष्णन्नत शत्रुद्वारा भयभेद पीडा शान्त्यर्थं च अद्य दिवसे विशेषतरं समस्त यजमानस्य जन्म कुण्डल्यां वर्षकुण्डल्यां लग्न दशा सुख कुयोग निवारणार्थे पुनः प्रथम चतुर्थ सप्तम अष्टम द्वादश स्थाने कुग्रह शान्त्यर्थं नवम एकादशमे सुग्रह सुफल प्राप्त्यर्थं च एवं मम यजमानस्य समस्त पितृतन्त्र शान्त्यर्थं च अद्य दिवसे यथाशक्ति विप्र प्रसादरूपेण आशीर्वाद प्राप्त्यर्थं च यथाशक्ति विप्रभोजनार्थे विशेषतः मम यजमानस्य काश्यप गोत्रोत्पन्नो हिरंजे गुड्डू सेठी जी द्वारा एक ब्राह्मण भोजनं काश्यप गोत्रोत्पन्नो उत्तरा भाद्रपद नाम्ने नक्षत्रान्तरे मीन राशि अंतर्गते प्रसन्न नारायण TS जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्नो अंकुश नेगी जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्नो अंकित पटेल जी द्वारा एक ब्राह्मण भोजन गौतम गोत्रोत्पन्न सोनल नरेंद्र मेहता जी द्वारा एक ब्राह्मण भोजन कौडिन्यास गोत्रोत्पन्न अय्यागरी वीरेश्वर शर्मा जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न प्रकाश मेहता जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न सरस्वती नटराजन जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न प्रदीप वसुन्नी जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्न स्वप्निल धर दुबे जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्न डिम्पल जी द्वारा एक ब्राह्मण भोजनम सांडिल्य गोत्रोत्पन्न अर्नवी जी द्वारा एक ब्राह्मण भोजनम शिवा गोत्रोत्पन्न तमिल इलाकियान N जी द्वारा एक ब्राह्मण भोजन शिवा गोत्रोत्पन्न कलेवानी LM जी द्वारा एक ब्राह्मण भोजनम कृष्णार्थी गोत्रोत्पन्न राजीव कुमार भाई देसाई जी द्वारा एक ब्राह्मण भोजनम कौडिन्य गोत्रोत्पन्न तरिता स्वामी जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्रोत्पन्न अजय कंधवी जी द्वारा एक ब्राह्मण भोजनम शिवा गोत्रोत्पन्न रामानाथन शिवा वालन जी द्वारा एक ब्राह्मण भोजनम भारद्वाज गोत्रोत्पन्न दयाकर श्रीनिवास गिड्डम जी द्वारा एक ब्राह्मण भोजनम अग्नि गोत्रोत्पन्न सल्लू शर्मा जी द्वारा एक ब्राह्मण भोजनम भारद्वाज गोत्रोत्पन्न सीमा धरदुबे जी द्वारा एक ब्राह्मण भोजनम खत्री गोत्रोत्पन्न संजय साहानी जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्न मधुवाला जोशी जी द्वारा 5 ब्राह्मण भोजन काश्यप गोत्रोत्पन्न आशीष दुबे जी द्वारा एक ब्राह्मण भोजन कपिल काश्यप गोत्रोत्पन्न कुशल सिंह विष्ट जी द्वारा एक ब्राह्मण भोजन पारासर गोत्रोत्पन्न प्रकाश कुमार मोहन पात्रा जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न सतीश कुमार शंकर पुजारी जी द्वारा एक ब्राह्मण भोजन वाल्मीकि गोत्रोत्पन्न तुषार जी द्वारा एक ब्राह्मण भोजन हरिताशा गोत्रोत्पन्न नीलिमा मल्लादी जी द्वारा एक ब्राह्मण भोजन पापड़वाल गोत्रोत्पन्न खेमराज श्रीमाल जी द्वारा एक 6 ब्राह्मण भोजन गौतम गोत्रोत्पन्न मंदार सुधाकर भट्टी जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न सुमित बत्रा जी द्वारा एक ब्राह्मण भोजनम शिवा गोत्रोत्पन्न V Sai Krishna जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न सौरभ काश्यप जी द्वारा एक ब्राह्मण भोजन साडिंद्य गोत्रोत्पन्न श्रीमती प्रणति दत्ता जी द्वारा एक ब्राह्मण भोजन गौतम गोत्रोत्पन्न किशोरी जाखड़ी जी द्वारा एक ब्राह्मण भोजन चावनाशा गोत्रोत्पन्न प्रवीण शराफ जी द्वारा एक ब्राह्मण भोजन वत्स गोत्रोत्पन्न मुकुंद माधव जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्रोत्पन्न देव शाह जी द्वारा एक ब्राह्मण भोजनम पैदी पाला गोत्रोत्पन्न पौथुला वेंकट रमाना जी द्वारा एक ब्राह्मण भोजनम भारद्वाज गोत्रोत्पन्न श्वेतांशु कोकरेदी जी द्वारा एक ब्राह्मण भोजनम गर्ग गोत्रोत्पन्न गर्ग भारद्वाज गोत्रोत्पन्न दीक्षा शुक्ला जी द्वारा एक ब्राह्मण भोजनम श्रीवत्स गोत्रोत्पन्न आनंद कुमार कस्तूरी जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न अलकेश प्रताप सिंह जी द्वारा एक ब्राह्मण भोजनम श्रीवत्सा गोत्रोत्पन्न S रंगा स्वामी अय्येगर जी द्वारा एक ब्राह्मण भोजनम सांडिल्य गोत्रोत्पन्न श्रीलाल सिंह जी द्वारा एक ब्राह्मण भोजनम पाराशर्य गोत्रोत्पन्न DS Venkataiah Sethi जी द्वारा एक ब्राह्मण भोजनम चेरू कुपाला गोत्रोत्पन्न तिरुमारेडी हेमंत कुमार जी द्वारा एक ब्राह्मण भोजन नूरपुरिया गोत्रोत्पन्न हरिशंकर जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न रोहित दीपक मध्यान जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न तमाल चटर्जी द्वारा एक ब्राह्मण भोजन काश्यप गोत्रोत्पन्न सुरेश चिनालकर जी द्वारा एक ब्राह्मण भोजनम भारद्वाज गोत्रोत्पन्न श्रीनिवासन जी द्वारा एक ब्राह्मण भोजन वाल्मीकि गोत्रोत्पन्न तुषार जी द्वारा एक ब्राह्मण भोजन गर्ग गोत्रोत्पन्न प्रभुदयाल रुंगटा जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्न जयदेव पार्थ सारथी जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्न श्वेता आचार्य जी द्वारा एक ब्राह्मण भोजन सांडिल्य गोत्रोत्पन्न सौम्यदीप चक्रवर्ती जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्न श्याम सुंदर गोविंद दल भिड़े जी द्वारा एक ब्राह्मण भोजन बच्चा गोत्रोत्पन्न किशलय चक्रवर्ती जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्रोत्पन्न निखिल शरद कांत। कुलकर्णी जी द्वारा एक ब्राह्मण भोजनम, गर्ग गोत्रोत्पन्न मयंक जैन जी द्वारा एक ब्राह्मण भोजनम, अथरिया गोत्रोत्पन्न मोहन शंकर नारायणन जी द्वारा एक ब्राह्मण भोजन, जोनुला गोत्रोत्पन्न पी तन्ना जी द्वारा एक ब्राह्मण भोजन, बच्चे गोत्रोत्पन्न गोपाल कृष्ण शुभराया भट्ट जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न नीति गुप्ता जी द्वारा एक ब्राह्मण भोजन, धानिया गोत्रोत्पन्न बलेराम जी द्वारा एक ब्राह्मण भोजन, भातरा गोत्रोत्पन्न सुनील सोनी जी द्वारा एक ब्राह्मण भोजन, गार्गी गोत्रोत्पन्न वेंकट रमन जी द्वारा एक ब्राह्मण भोजन, कौडिन्य गोत्रोत्पन्न मनीष धारेश्वर जी द्वारा एक ब्राह्मण भोजन, नागुला गोत्रोत्पन्न अगुरु राम मोहन राव जी द्वारा एक ब्राह्मण भोजन, कौशल गोत्रोत्पन्न नीरज कुमार चावला जी द्वारा एक ब्राह्मण भोजन, हरिता गोत्रोत्पन्न रामनाथन मानी जी द्वारा एक ब्राह्मण भोजनम, कौडिन्यासा गोत्रोत्पन्न अय्यागारी वीरेश्वर शर्मा जी द्वारा एक ब्राह्मण भोजन, फरसोया गोत्रोत्पन्न लोकेश खंडेलवाल जी द्वारा एक ब्राह्मण भोजन, वीर वंश गोत्रोत्पन्न गगन साहनी जी द्वारा एक ब्राह्मण भोजन, कौशल गोत्रोत्पन्न ओम मेहरा जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न स्नेहा शोक चौहान जी द्वारा एक ब्राह्मण भोजन, विश्वामित्र गोत्रोत्पन्न समर कुमार मित्रा जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न अमिताभ मिश्रा जी द्वारा एक ब्राह्मण भोजन, गोयल गोत्रोत्पन्न विपुल गोयल जी द्वारा एक ब्राह्मण भोजनम, सैकड़ा गोत्रोत्पन्न श्री वेद प्रकाश गुप्ता के पूर्वज जी द्वारा एक ब्राह्मण भोजनम, भारद्वाज गोत्रोत्पन्न स्मिता आचार्य जी द्वारा एक ब्राह्मण भोजनम, वंसल गोत्रोत्पन्न जयप्रकाश अग्रवाला जी द्वारा एक ब्राह्मण भोजन, वंसल गोत्रोत्पन्न जयप्रकाश अग्रवाला जी द्वारा एक ब्राह्मण भोजन, शंखश्या गोत्रोत्पन्न प्रदीप कुमार भुयान जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न शंकर शखाराम नायक जी द्वारा एक ब्राह्मण भोजन, शिवा गोत्रोत्पन्न और मुगम जी के द्वारा मुगम के जी द्वारा एक ब्राह्मण भोजन, मत्स्य गोत्रोत्पन्न सिद्धेश देसाई जी द्वारा एक ब्राह्मण भोजन, गर्ग गोत्रोत्पन्न मयंक जैन जी द्वारा एक ब्राह्मण भोजन, विष्णु गोत्रोत्पन्न मथिया जगन एल जी द्वारा एक ब्राह्मण भोजन, श्री वत्स गोत्रोत्पन्न श्री दीक्षित जी द्वारा एक ब्राह्मण भोजन, शांडिल्य गोत्रोत्पन्न वर्तिका जी द्वारा एक ब्राह्मण भोजनम, वत्स गोत्रोत्पन्न गोपाल कृष्ण शुभराया भट्ट जी द्वारा एक ब्राह्मण भोजन, भारद्वाज गोत्रोत्पन्न अवधेश जानी जी द्वारा एक ब्राह्मण भोजन, मानक भंडारी वत्स गोत्रोत्पन्न सुनील माथुर जी द्वारा एक ब्राह्मण भोजन, पवार गोत्रोत्पन्न अमित जी द्वारा एक ब्राह्मण भोजन, कपिल गोत्रोत्पन्न प्रियंका उत्तम जगदाले जी द्वारा एक ब्राह्मण भोजन, वत्स गोत्रोत्पन्न पद्मकर वासुदेव प्रभु खानोलकर जी द्वारा एक ब्राह्मण भोजन, नागेंद्र गोत्रोत्पन्न यरिया जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न दिलीप टी किरकर जी द्वारा एक ब्राह्मण भोजन, शिवा गोत्रोत्पन्न अरुण कुमार जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न आशीष निगम जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न विजय भगवती प्रसाद यादव जी द्वारा एक ब्राह्मण भोजनम, पोगुनोला गोत्रोत्पन्न शरद चंद्र दम्मा दप्पू जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न अनिता जी द्वारा एक ब्राह्मण भोजनम, काश्यप गोत्रोत्पन्न जयलक्ष्मी जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न आलोक कुमार जी द्वारा एक ब्राह्मण भोजन, कौडिन्यास गोत्रोत्पन्न अय्यागारी वीरेश्वर शर्मा जी द्वारा एक ब्राह्मण भोजन, विष्णु गोत्रोत्पन्न मथि या झागन जी द्वारा एल जी द्वारा एक ब्राह्मण कुंडन्या गोत्रोत्पन्न संदीपन बाला साहेब सिंधी जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न श्री मेघश्याम दत्ताराम करालकर जी द्वारा एक ब्राह्मण भोजन, नागलिंगम जी द्वारा एक ब्राह्मण भोजनम, सोना गोत्रोत्पन्न जतिन बाला साहेब बोराड़े जी द्वारा एक ब्राह्मण भोजनम, सवर्ण गोत्रोत्पन्न रघुनाथन गांगुली जी द्वारा एक ब्राह्मण भोजन, कौशल गोत्रोत्पन्न अभिनंदन कपूर जी द्वारा एक ब्राह्मण भोजनम, शुभ गोत्रोत्पन्न जयदीप अरोड़ा जी द्वारा एक ब्राह्मण भोजनम, पमी टीपाला गोत्रोत्पन्न श्री साई स्वरूप कोमिनेगी जी द्वारा एक ब्राह्मण भोजन, वत्स गोत्रोत्पन्न आदित्य चौधरी जी द्वारा एक ब्राह्मण, काश्यप गोत्रोत्पन्न देवी दास दशरथ राउत जी द्वारा एक ब्राह्मण भोजन, गौतम गोत्रोत्पन्न रितेश चतुर्वेदी जी द्वारा एक ब्राह्मण भोजन, पेड़ी बाला गोत्रोत्पन्न घंटी मोहन राव जी द्वारा एक ब्राह्मण भोजन, मरीचि गोत्रोत्पन्न विष्णु चोपड़े जी द्वारा एक ब्राह्मण भोजन, वात्स्य गोत्रोत्पन्न विदेश लाहिरी चक्रवर्ती जी द्वारा एक ब्राह्मण भोजनम, पुनाचा गौतम गोत्रोत्पन्न किशोरी जाखड़ी भास्कर कुलकर्णी जी द्वारा एक ब्राह्मण भोजनम, वत्स्य गोत्रोत्पन्न विनय कुमार त्यागी जी द्वारा एक ब्राह्मण भोजन, काश्यप गोत्रोत्पन्न समेता गुप्ता चौधरी जी द्वारा एक ब्राह्मण भोजन, कौडिन्यासा गोत्रोत्पन्न अय्यगारी वीरेश्वर शर्मा जी द्वारा एक ब्राह्मण भोजनम, हरिथाशा गोत्रोत्पन्न सुजाता रामा गुड्डू जी द्वारा एक ब्राह्मण भोजनम, वत्स्य गोत्रोत्पन्न गौर सुंदर हाजरा जी द्वारा एक ब्राह्मण भोजनम, काश्यप गोत्रोत्पन्न संजय जाधव जी द्वारा एक ब्राह्मण भोजनम, मंडेका गोत्रोत्पन्न दिनेश कुमार गुप्ता जी द्वारा एक ब्राह्मण भोजनम, भारद्वाज गोत्रोत्पन्न कारणवीर सिंह जी द्वारा एक ब्राह्मण भोजनम, धालीवाल गोत्रोत्पन्न वचन कौर जी द्वारा एक ब्राह्मण भोजनम, गौतम गोत्रोत्पन्न अरूप कुमार वसु जी द्वारा एक ब्राह्मण भोजन, वशिष्ठ गोत्रोत्पन्न विष्णुराज खर्ची जी द्वारा एक ब्राह्मण भोजन, श्रीवत्स गोत्रोत्पन्न शैला वालवेकर जी द्वारा एक ब्राह्मण भोजनम, शुभ गोत्रोत्पन्न हर्षित पेड़ामकर जी द्वारा एक ब्राह्मण भोजनम, सवर्ण गोत्रोत्पन्न शिव शंकर प्रसाद सिंह जी द्वारा एक ब्राह्मण भोजन, वत्स गोत्रोत्पन्न गोपाल कृष्ण सुब्राया भट्ट जी द्वारा एक ब्राह्मण भोजन, मलन हंस गोत्रोत्पन्न मास्टर अंशुल भट्ट जी द्वारा एक ब्राह्मण भोजनम भावना सातरा जी द्वारा एक ब्राह्मण भोजनम पैदी पाला गोत्र कोटरी सूर्य नारायण जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र सुनील रमाकांत सेठे जी द्वारा एक ब्राह्मण भोजनम धानिया गोत्र भलेराम जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र अलकेश प्रताप सिंह जी द्वारा एक ब्राह्मण भोजनम वडगा शिला गोत्र सुरेश विस्म सेठी जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र थोटा सुब्रमण्यम जी द्वारा एक ब्राह्मण भोजनम लोमस गोत्र अमित शर्मा जी द्वारा एक ब्राह्मण भोजनम काउंटिन्या गोत्र सुब्रमण्यन जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र सौदराजन जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र अभिषेक चटर्जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र रमेश कुमार भट्ट जी द्वारा एक ब्राह्मण भोजनम शिवा गोत्र युवराज बाबू जी द्वारा एक ब्राह्मण भोजनम हंसलास गोत्र सुदीप तलवार जी द्वारा एक ब्राह्मण भोजनम विधान गोत्र महेंद्र जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र सुशील जाधव जी द्वारा एक ब्राह्मण भोजनम कृष्णात्रिय गोत्र मोहित कुमार शर्मा जी द्वारा एक ब्राह्मण भोजनम भारद्वाज गोत्र आर्यन राम कुमार सिंह जी द्वारा एक ब्राह्मण भोजनम कौशल गोत्र ओपी शर्मा माणिक जी शर्मा जी द्वारा एक ब्राह्मण भोजनम सरथीर्थर गोत्र प्रवीण राय कुंडलिया जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र प्रवीण रमणीक लाल कारिया जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र भरत कांतीलाल मेहता जी द्वारा एक ब्राह्मण भोजनम पुंडरीक गोत्र कृष्ण कांत पोपट जी द्वारा एक ब्राह्मण भोजनम क्षमवान गोत्र अमृतलाल खंडेडिया जी द्वारा एक ब्राह्मण भोजनम भारद्वाज गोत्र वैभव शर्मा जी द्वारा एक ब्राह्मण भोजनम हरि सा गोत्र GN Srinath ji द्वारा एक ब्राह्मण भोजनम श्रीवत्सा गोत्र हरगोपाल नंदूरी जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र पार्थ सारथी हलदार जी द्वारा एक ब्राह्मण भोजनम नूरपुरिया धनिष्ठा नक्षत्रांतरे मकर राशि अंतर्गत गोविंद सिंह कुशवाहा जी द्वारा एक ब्राह्मण भोजनम राशि जातक गोविंद सिंह कुशवाहा जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र राजेंद्र प्रसाद सावा जी द्वारा एक ब्राह्मण भोजनम वज्र आयुध गोत्र डी कुबेर जी द्वारा एक ब्राह्मण भोजनम अंगिरस गोत्र नीतीश चौबे जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र पुष्कराज हेमंत होलकर जी द्वारा एक ब्राह्मण भोजनम काश्यप गोत्र विवेक देशमुख जी द्वारा एक ब्राह्मण भोजनम कौशिक गोत्र राहुल बोलार प्रभाकर जी द्वारा एक ब्राह्मण भोजनम वत्स गोत्र दिलीप सिंह शंकर सिंह परदेशी द्वारा एक ब्राह्मण काश्यप गोत्र प्रेमचंद श्रीनाथ गुप्ता जी द्वारा एक ब्राह्मण भोजनम विष्णु गोत्र हस्त नक्षत्रांतरे भास्कर शेट्टी जी द्वारा एक ब्राह्मण भोजन भारद्वाज गोत्र रवि सुभाष सखला जी द्वारा एक ब्राह्मण भोजन जिंदर गोत्र सुरेंद्र जंडियाल जी द्वारा एक ब्राह्मण भोजन भूर भुवा गोत्र शिवपुरी गोस्वामी जी द्वारा एक ब्राह्मण भोजन सानिल गोत्र ब्रजनंदन तिवारी जी द्वारा एक ब्राह्मण भोजन एवं विशेष अति दिवसे विप्र प्रसाद हेतवे अति दिवसे यथाशक्ति ब्राह्मण भोजनांतरे ब्राह्मण आशीर्वाद फल प्राप्त यथाशक्ति ब्राह्मण भोजनम च अहं करिष्ये। अक्षतपुष्पाणि गृहीत्वा पूजा प्रतिज्ञा संकल्पः। ॐ विष्णोर्विष्णु विष्णु विष्णुः अद्य हि ब्राह्मणो नित्य प्रार्थे श्री श्रीतवारः कल्पे वैवस्मन्वन्त्रे अष्टाविंशतमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भूर्लोके भरतखण्डे भारतवर्षे आर्यवृत्ते गतिसान्द्रते पुण्यप्रदेशे बदरीकारण्यमध्ये केदारखण्डान्तर्गते दक्ष प्रजाक्षेत्रे हरिद्वार क्षेत्रान्तर्गते आद्य दिवसे अत्र स्थाने विशेषतः आद्य दिवसे कालनाम्ने संवत्सरे शुभे शुभमासोत्तम मासान्तर्गते श्रावणमासे शुभे कृष्णपक्षे सुपुण्यनाम्नोत्थितः अमावस्यनाम्नोत्थितः मघानाम्ने नक्षत्रान्तरे शिवयोगान्तरे चतुष्पदयोगान्तरे करणान्तर्गते चन्द्रवासरामितां श्रुति स्मृति प्राणफलप्राप्त्यर्थे विशेषतर मम यजमानस्य देवधाम द्वारा समस्त यजमानस्य सकलकामना सिद्ध्यर्थे श्रुति स्मृति प्राणफलप्राप्त्यर्थे अप्राप लक्ष्मी प्राप्त्यर्थे प्राप लक्ष्मी चिरकाशनार्थपुरं शत्रु द्वारा भय व्याधि पीडा शान्त्यर्थं शत्रु द्वारा कुमंत्र कुयंत्र कुपाट कुतंत्र कुदृष्टि शान्त्यर्थं च एवं विशेषतर मम यजमानस्य समस्त यजमानस्य जन्म कुण्डल्यां वर्षकुण्डल्यां लग्नदशा सुखसा कुयोग निवारणार्थे पूर्वकं प्रथम चतुर्थ सप्तम अष्टम द्वादश स्थाने क्रूरग्रह शान्त्यर्थं नवम एकादश स्थाने शुभग्रह सुफल प्राप्त्यर्थं च एवं समस्त यजमानस्य तस्य समस्त पितृतरण तारण हेतवे सुधा तृषा शान्त्यर्थं च स्वर्गादिलोक प्राप्त्यर्थं च अद्य दिवसे यथा यथाशक्ति गौ सेवा निमित्त चरुदानं च अहं करिष्ये। विशेषतर मम यजमानस्य देवधाम द्वारा प्रथम यजमानस्य काश्यप गोत्रोत्पन्नो हेरंजय गुंडू शेट्टी जी द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न उत्तराभाद्रपद नामने नक्षत्रांते मीन राशि अंतर्गते भारद्वाज मीन राशि अंतर्गते दीर्घमायु प्रसन्न नारायण टीएस जी द्वारा एक गौ सेवा निमित्त भारद्वाज गोत्रोत्पन्न अंकुश नेगी जी द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न अंकित पटेल जी द्वारा एक गौ सेवा निमित्त गौतम गोत्रोत्पन्न सोनल नरेंद्र मेहता जी द्वारा एक गौ सेवा निमित्त कौंडिन्यास गोत्रोत्पन्न अय्यागरी वीरेश्वर शर्मा जी द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न प्रकाश मेहता जी द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न सरस्वती नटराजन जी द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न प्रदीप वसुन्नी जी द्वारा एक गौ सेवा निमित्त भारद्वाज गोत्रोत्पन्न स्वप्निलधर दुबे जी द्वारा भारद्वाज गोत्रोत्पन्न स्वप्निलधर दुबे जी द्वारा एक गौ सेवा निमित्त भारद्वाज गोत्रोत्पन्न डिम्पल जी द्वारा एक गौ सेवा निमित्त सांडिल्य गोत्रोत्पन्न अर्नवी we जी द्वारा एक गौ सेवा निमित्त शिवा गोत्रोत्पन्न तमिल एलांकियान एन जी द्वारा एक गौ सेवा निमित्त शिवा गोत्रोत्पन्न कलेवानी एल एम जी द्वारा एक गौ सेवा निमित्त कृष्णार्थी गोत्रोत्पन्न राजीव कुमार भाई देसाई जी द्वारा एक गौ सेवा निमित्त कौंडिन्य गोत्रोत्पन्न तरिता स्वामी जी द्वारा एक गौ सेवा निमित्त कौंडिन्य शिव गोत्रोत्पन्न रामानाथन शिवा वालन जी द्वारा एक गौ सेवा निमित्त भारद्वाज गोत्रोत्पन्न दयाकर श्रीनिवास गड्डम जी द्वारा एक गौ सेवा निमित्त अग्नि गोत्रोत्पन्न शल्लू शर्मा जी द्वारा एक गौ सेवा निमित्त भारद्वाज गोत्रोत्पन्न सीमा धर दुबे जी द्वारा एक गौ सेवा निमित्त खत्री गोत्रोत्पन्न संजय साहानी जी द्वारा एक गौ सेवा निमित्त भारद्वाज गोत्रोत्पन्न मधुवाला जोशी जी द्वारा एक पाँच पाँच गौ सेवा निमित्त काश्यप गोत्रोत्पन्न आशीष दुबे जी द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न कुशल सिंह विष्णु जी द्वारा एक गौ सेवा निमित्त श्री विष्णु गोत्रोत्पन्न गिरी जी द्वारा एक गौ सेवा निमित्त पारासर गोत्रोत्पन्न प्रकाश कुमार मोहपात्रा जी द्वारा एक गौ सेवा निमित्त सतीश कुमार शंकर पुजारी जी द्वारा एक गौ सेवा निमित्त वाल्मीकि गोत्रोत्पन्न तुषार जी द्वारा एक गौ सेवा निमित्त हरिताशा गोत्रोत्पन्न नीलिमा मलादी जी द्वारा एक गौ सेवा निमित्त पापड़ावाल गोत्रोत्पन्न खेमराज श्रीमाल जी द्वारा छह गौ सेवा निमित्त गौतम गोत्रोत्पन्न मंदार सुधाकर भट्टे जी द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न सुमित बत्रा जी द्वारा एक गौ सेवा निमित्त शिवा गोत्रोत्पन्न we Sai Krishna ji द्वारा एक गौ सेवा निमित्त काश्यप गोत्रोत्पन्न सौरभ काश्यप जी द्वारा एक गौ सेवा निमित्त सांडिल्य गोत्रोत्पन्न श्रीमती प्रणति दत्ता जी द्वारा एक गौ सेवा निमित्त गौतम गोत्रोत्पन्न किशोरी जाखड़ी जी द्वारा एक गौ सेवा निमित्त चावनाशा गोत्रोत्पन्न प्रवीण सराफ जी द्वारा एक गौ सेवा निमित्त वत्स गोत्रोत्पन्न मुकुंद माधव जी द्वारा एक गौ सेवा निमित्त। पुनः च मम यजमानस्य देवधाम द्वारा अद्य दिवसे समस्त यजमानस्य सकल कामना सिद्ध्यर्थे श्रुति स्मृति प्राण फल प्राप्त्यर्थे अप्राप लक्ष्मी प्राप्त्यर्थे प्राप लक्ष्मी चिरकाशनार्थपुरं शत्रुरा भय व्याधि पीडा शान्त्यर्थं शत्रुरा कुमंत्र केन्द्र कुपाट कुतंत्र कुदृष्टि शान्त्यर्थं च एवं मम यजमानस्य जन्म कुण्डल्यां वर्षकुण्डल्यां लग्नसा सूक्ष्म कुयोग निवारणार्थे पुरं प्रथम चतुर्थ सप्तम अष्टम द्वादश स्थाने क्रूरग्रह शान्त्यर्थं नवम एकादश स्थाने शुभग्रह सुफल प्राप्त्यर्थं च एवं मम यजमानस्य समस्त यजमानस्य तस्य समस्त पितृतरण तारण सुधातृषा शान्त्यर्थं च एवं गौ भक्ति अर्थे गौ सेवा निमित्त आशीर्वाद रूपेण संपूर्ण फल प्राप्त्यर्थं च यथा शक्ति गौ सेवा निमित्त चरुदानं च अहं करिष्ये। गांगवारी मनोहारी मुरारी चरणच्युतम्। गांगवारी मनोहारी मुरारी चरणसुतं त्रिपुरारी शिरस्सारी पापहारी पुनातु मां। देवी सुरेश्वरी भगवते गंगे। तव पद कमले भागीरथि सुख दाहिनी माता स्तव जल महिमा निगमे ख्याता। नाहं जाने तव महिमानं पाहि कृपा महिमाम ज्ञानं। हरिपद पाद्य तरणी गंगे हिम विधुमुक्ता धवल तरंगे। दूरे कुरु मम दुष्कृति भारं कुरु कृपया भव सागर पारं। तब जल ममलम येन निपीतं परम पदम खलु तेन गृहीतं। मातर गंगे त्वयो भक्त्या किल तं द्रष्टुनायमासक्त्या। पतितो द्वारे जानवे गंगे खंडित गिरिवर मंडित भंगे। दे दूरे कुरु मम दुष्कृति भारं कुरु कृपया भव सागर पारं। तब जल ममलम येन निपेतं परम पदम खलु तेन गृहीतं। मातर गंगे त्वयो भक्त्या किल तं द्रष्टुनायमासक्त्या। पतिता द्वारिणि जानवी गंगे खंडित गिरिवर मंडित भंगे। भीष्म जननी हे मुनिवर कन्ने पतित निवारिणी त्रिभुवन। कल्पलतामेव फलदां लोके प्रणमति यस्त्वां न पतति शोके। पारावार विहारिणि गंगे विमुख युवते कृत तरलापांगे। तब चेन्माता स्त्रोत्रास्नाता पुनरपि जठरे सोऽपि न जाता। नरक निवारिणि जानवी गंगे खंडित गिरिवर मंडित भंगे। भीष्म जननी है मुनिवर कन्ने पतित निवारिणि त्रिभुवन धन्ये। कल्पलतामेव फलदां लोके प्रणमति यस्त्वां न पतति शोके। पारावार विहारिणि गंगे विमुख युवति कृत तरलापांगे। तव चेन्माता स्तोत्रास्नादा पुनरपि जठरे सोऽपि न जाता। नरक निवारिणि जानवी गंगे खंडित गिरिवर मंडित भंगे। भीष्म जननी मुनिवर कन्ने पतित निवारिणि त्रिभुवन धन्ये। कल्पलतामिव फलदां लोके प्रणमति यस्त्वां न पतति शोके। पारावार विहारिणि गंगे विमुख युवति कृत तरलापांगे। तब चेन्माता स्त्रोत्रास्नाता पुनरपि जठरे सोऽपि न जाता। नरक निवारिणि जानवी गंगे कलुष बिना। दक्षिणी महिमोतुङ्गे पुनरसदङ्गे पुण्यतरङ्गे जय जय जानवी करुणापङ्गे इन्द्रमुकुटमणि राजित चरणे शुभदे शुभदे मृत्य शरण्ये रोगम शोकम तापम पापम हर मे भगवती कुमति कलापम त्रिभुवन सारे वसुधारे त्वमसि गतिर्मम खलु संसारे अलकानन्दे परमानन्दे गुरु करुणामयी कातर वन्दे तव तट निकटे यस्य निवास खलु वैकुण्ठे तस्य निवास वरमिह नीरे कमठमीना किं वा तीरे शरटाक्षीणा अथवा स्वपचो मलिनो दीनास्तव नहि दूरे नृपतकुलीना भो भुवनेश्वरि पुण्ये धन्ये देवी द्रवमयि मुनिवर कन्ये गङ्गास्तभमिव ममलमनित्यं पठति नरो यः स जयति सत्यं येषां हृदये गङ्गा भक्ति तेषां भवति सदा सुखमुक्ति मधुराकान्ता पञ्चटिकाभिः परमानन्द कलित ललिताभिः गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं शङ्कर सेवकं शङ्कर रचितं पठति सुखे सभा इति च समाप्ता देवी सुरेश्वरी भगवती गङ्गे त्रिभुवन तारिणी तरल तरंगे। हमारे राम जी से राम राम कहियो जी हनुमान। बोल पवन सुत हनुमान की जय। राजा रामचंद्र भगवान जगत जननी सीता मैया की जय। गंगा मैया की जय। जय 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 जग पावनी जयति देव शरि गंग जय शिव जटा अनुपम तुंग तरंग जय जग जननी हरण अघ खानी आनंद करनी गंगा महारानी जय भागीरथी सुर सरी माता कलिमल मूल दलन बी जय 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 हनुसुताग हननी भीषम की माता जग जननी धवल घमल धल मम तनुषा जय नखि सद शरद चंद्र झबि वाहन मकर भीमल सुच सोहे अमिय कलस करि लखि मन मोहे जड़ित रत्न कंचन आभूषण हियमणि हरे हरणि तम दूषण जग पावनि त्रह तापन सावनि तरल तरंग तंग मन भावनि जोगण भदेते पूज्य प्रधान तिहुते प्रथम गंग स्नान ब्रह्म कमंडल वासिनी देवी श्री प्रभुपद पंकज सुख सेवी 60 सहस्र सगर सुत तारयु गंगा सागर तीरथ धारय अघम तरंग उठ्यो मन भावन लखि तीरथ हरिद्वार सुहावन तीरथ राज प्रयाग अक्षवट धरय मातु पुनि काशी करवट धनि धनि सुर सरि स्वर्ग की सीढ़ी तारणे अमित पितृपद पीढ़ी भागीरथि तप कियो अपारा धियो ब्रह्म तब सुर सरि धारा जब जग जननी चलो लहराई। शंभु जटा महरयो समाये वरस प्रयंत गंगा महारानी रहे शंभु के जटामूलाने मुनि भागीरथि शंभु ही ध्यायो तब एक बूंद जटा से पायो ताते मातु भई त्रैधारा मृत्यु लोक नभरो गई पाताल प्रभावती नामा मंदाकिनी गई गगन ललामा मृत्यु लोक जानवी सुहावनी कलिमल हरणे अगम जुग पावनी धनि मैया तब महिमा भा धर्म धरे कलि कलस कुठारी मोत प्रभावती धनि मंदाकिनी धनि सुर सरित सकल भयन पान करत निर्मल गंगा जल पावन मन इच्छित अनंत फल पूरब जन्म पुण्य जब जागत तब ही ध्यान गंग महालागणित नव शुभ संपति लहे धरे गंग का ध्यान। अंत समय सुरपुर बसे सादर बैठ विमान संबद भुज नवति श्री राम जन्म दिन चैत पूर्ण जालिसा कियो हरि भक्त निहित नित गंगा मैया की जय। मंत्रार्थ सन्तु पूर्णास्तु।